नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहंकारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यं इति सत्यं सत्यमेव सत्यं इति सत्यं सत्यमेव सत्यम्। मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहंकारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम्। मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहंकारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम्। मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहंकारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम्। मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहंकारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः
एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यं इति सत्यं सत्यमेव सत्यं इति सत्यं सत्यमेव सत्यम् ॐ मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहङ्कारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहङ्कारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् मोक्षो नाम जीवस्य विमुक्तिः एतस्मात् इन्द्रियाणां विमुक्तिः एतस्मात् अहङ्कारात् विमुक्तिः एतस्मात् मनसो विमुक्तिः एतस्मात् ज्ञातस्य बन्धात् विमुक्तिः एतस्मात् संस्कृतेर्बन्धात् विमुक्तिः एतस्मात् समाजस्य बन्धात् विमुक्तिः एतस्मात् कर्मणो बन्धात् विमुक्तिः इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् इति सत्यं सत्यमेव सत्यम् ॐ